हरिः ॐ मन्यो वेदद्वज्रसायकसः ओजः पुष्यति विश्वमानुषको साह्यामदा समार्यन्त्वया युजा सहस्कृतेन सहस्वता मन्युरिन्द्रो मन्युरेवास देवो मन्युर्होता वरुणो जातवेदाः मन्यं विषहीलते मानुषीर्याः पाहिनो मन्यो तपसा सजोषाः अभीहि मन्यो तपसस्तवीयान् तपसा युजा विजाहि शत्रून् अमित्रः वृत्रः दस्युः च विश्वावसोऽन्यभरात्वन्नः त्वं हि मन्यो अभिभूत्योजा स्वयंभोर्भामो अभिमातिशाः विश्वचर्षणिः सहोरिः सह वानस्मास्वजः प्रतानासुधेहि अभागः सन्नपरेतो अस्मितवक्रत्वादविषस्य प्रचेतः तन्त्वा मन्यो अक्रतुर्जेनाहं स्वातनोर्बालदेयाय मेहि अयन्ते अस्म्युपमेह्यर्वा प्रतेचेन साहुरे विश्वधायः मन्यो वज्रेन्नभिमावृत्सहना वदस्यो हृदवो ध्यापेः अभिप्रेहि दक्षिणतो भावा मेधा वृत्राणि जङ्घनवभूरि जुहोमीते धरुणं मध्वो अग्रामुभावोपां सुप्रथमभिभावा त्वया मन्यो शरथमारुजन्तो हर्षमाणासो भृषितो मारुत्वः तिग्मेषवायुधा संशिशाना अभिप्रयन्तु नरो अग्निरोपाः अग्निरिव मन्यात्विषितः सहस्रसेनानीर्नः सहुरे होतयेधि हत्वा यशत्रून् विभाजस्व वेद ओजो मिमानो विमृधो नुदस्व सहस्वमन्यो अभिवादिमस्मै रुजन् मृणन् प्रमृणन् प्रेहि शत्रून् उग्रन्ते पाजो नन्वारो रुद्रे वसीवशन्नयत एकजत्वम् एको बहूनामासि मन्यवीडितो विषं विषयुधये संशीषाधि अकृत्तरुक्त्वया आयुजा वयन्त्युमन्तं घोषं विजयाय कृण्महे विजेशकृदिन्द्र इवानव प्रभो अस्माकं मन्यो अधिपा भवेह प्रियन्ते नाम सोहरे गृणीमसि विद्मातमुत्संयता बभूथ आभूत्या सहजावज्रजायकसहो बिभर्ष्य विभूतवुत्तारम् कृत्वा नामन्यो सह मेध्येधिमः धनस्य पुरोहोत संसृजे संसृष्टं धनमभयं समाकृतमस्मभ्यं दत्त्वा वरुणश्च मन्योः भयं दधाना हृदयेषु शत्र
गावः पराजितासो अपनिलयन्ताम् धन्वाना जुञ्जायेम धन्वाना तीव्रा समदो जयेम धनुःशत्रोरपकामं कृणोति धन्वाना सर्वा प्रदिशो जयेम शान्ता पृथिवी शिवमन्तरिक्षं द्योर्नो देव्यः यन्नो अस्तु शिवादिशः प्रदिश उद्दिशो नापो विश्वतः परिपान्त सर्वतः शान्तिः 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 एतैरायुष्कामः प्रजापशुकामो वा पुरस्ताद्दशहोतारमुदं च मुपदधाति यावत्पदम् हृदये यजुषे पत्न्यौ च दक्षिणतः प्राञ्चं चतुर्होतारम् पश्चादुतं च पञ्चहोतारम् उत्तरतः प्राञ्चगुं षड्होतारम् उपरिष्टात् प्राञ्चगुं सप्तहोतारम् हृदये यजोगुं पत्न्यश्च यथावकाशं ग्रहान् यथावकाशं प्रतिग्रहान् लोकं पृणाश्च सर्वाः सेता देवताः प्रेता अभीष्टा भवन्ति सङ्ग्रहण्येश्च यजते इमान् जनतागुं सङ्गृह्णानीति द्वादशरात्रिरशना भवति द्वादशमासाः संवत्सरः संवत्सरमेवावरुन्धे मौञ्जी भवति ओर्वै मुञ्जाः ऊर्जमेवावरुन्धे चित्रानक्षत्रं भवति चित्रं वा एतत्कर्म यदश्वमेधः समृद्ध्ये वैतां ब्रह्मणो वेद अमृतेनावृतां पुरीं तस्मै ब्रह्म च आयुः कीर्तिं प्रजां दधुः फाल्गुने मासि पूर्णायाम् उत्तरक्षेन्दुवासरे गोविन्दराजो भगवान् प्रादुरासीर्महामुने श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्।
ಮಗರಿಸ ಸನಿದಪ ಮಗರಿಸ ಅಡುಗರೆಗೆ ಮಾಟ ಅತನಿ ಮೀರದರು ಎಡೆಯನಿ ಚೋಟನು ಎಗೆನೆರಚು ಪ್ರಿಯಕೋ ಅಡುಗರೆಗೆ ಮಾಟ ನಾನು ಪುಲೇನೆ ಚೋಟ ನಂಬಿಕ ಚಾಲದು ಪೊಲ್ದು ನಾನು ಪುಲೇನೆ ಚೋಟ ನಂಬಿಕ ಚಾಲದು ಪೊಲ್ದು ಅನುಮಾನವೈನ ಚೋಟ ಅಂಟದು ರದಿ ನಾನು ಪುಲೇನೆ ಚೋಟ ನಂಬಿಕ ಚಾಲದು ಪೊಲ್ದು ಅನುಮಾನವೈನ ಚೋಟ ಅಂಟದು ರದಿ ఎనసినాడు వెంకటేశుడు నన్నింతలోనే ఎనసినాడు వెంకటేశుడు నన్నింతలోనే తనివిలేని చోట దైవారు కోర్పులు ఎనసినాడు వెంకటేశుడు నన్నింతలోనే తనివిలేని చోట దైవారు సగరి గమ పద పస సగరి సరి సరి దపస సగరి గమ పద పస సగరి సరి సరి దపస పద పని దప గమ ప గమ రి స సగ మగరి స సని దప మగరి స అడుగరెగి మాట అతని మీరದರು ఎడయని చోటను ఎగెనెరచు ప్రియమో అడుగరెగి మాట అతని మీరದರು ఎడయని చోటను ఎగెనెరచు ప్రియమో అడుగరెగి మాట ಇನ್ನುದಯ ಬಾರದೆ ದಾಸನ ಮೇಲೆ ಇನ್ನುದಯ ಬಾರದೆ ದಾಸನ ಮೇಲೆ ಕನ್ನಗ ಶಯನ ಶ್ರೀ ಪರಮ ಪುರುಷ ಹರಿಯೇ ಇನ್ನುದಯ ಬಾರದೆ ದಾಸನ ಮೇಲೆ ಪನ್ನಗ ಶಯನ ಶ್ರೀ ಪರಮ ಪುರುಷ ಹರಿಯೇ ಇನ್ನುದಯ ಬಾರದೆ ದಾಸನ ಮೇಲೆ ಪನ್ನಗ ಶಯನ ಶ್ರೀ ಪರಮ ಪುರುಷ ನಾನಾ ದೇಶಗಳಲ್ಲಿ ನಾನಾ ಬಂಧುಗಳಲ್ಲಿ ನಾನಾ ದೇಶಗಳಲ್ಲಿ ನಾನಾ ಬಂಧುಗಳಲ್ಲಿ
नाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद। प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ।